दुर्गाय नमः। ईश्वरवाच दुर्गा अष्टोत्तरशतनाम स्तोत्रं वः। शतनाम प्रवक्ष्यामि शृणुष्व कमलाननेह यस्यं प्रसादमात्रं दुर्गा प्रीता भवेत् सतीह। ओम सती साध्वीह भवप्रीता भवानीह भवमोचनीह भार्या दुर्गा जया चाद्या त्रिनेत्रं शूलधारिणीं पिनाकधारिणीं चित्राचण्डघण्टाः महातपाः मनोबुद्धि अहंकारचितरूपा चिताचितीयम्बः सर्वमन्त्रमयीः सतां सत्यानन्दस्वरूप्यम् अनन्ता भाविनीः भव्या अभव्याः सदा गतियः। सांभवी देव माता च चिंता रत्न प्रिया सदा सर्वविद्याः दक्ष कन्या दक्ष यज्ञ विनाशिनीं अपरणां च पाटलाहवती